वेदसार शिवस्तोत्रम् पशूनाम् पतिम् पापनाशम् परेशम् गजेन्द्रस्य कृत्तिम् वसानम् वरेण्यम् जटाजूटमध्ये स्फुरद्गाङ्गवारिम् महादेवमेकम् स्मरामि स्मरारिम् महेशम् सुरेशम् सुरारातिनाशम् विभुम् विभुत्यङ्गभूषम् विरूपाक्षमिन्वर्कवः नििनेत्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रम् गिरीशं गणेशं गले नीलवर्णं गवेन्द्राधिरूढं गुणातीतरूपम् भवम् भास्वरं भवानी भवानीकलत्रं भजे पञ्चवक्त्रम् शिवाकान्तशम्भोषशाङ्कार्धमौळे महेशानशूलिन् जटाझूटदारिन् त्वमेको जगद्व्यापको विश्वरूप प्रसीद प्रसीद परात्मानमेकं जगद्बीजमाद्यं निरीहं निराकारमोङ्कारवेद्यम् यतो जायते पाल्यते येन विश्वं तमीशं भजे लीयते यत्र विश्वम् न भूमिर्न चापो न वह्निर्न वायुर्न चाकाशमास्तेन तन्द्रा न निद्रा न चोष्णं न शीतं न देशो न वेषो न यस्यास्तिमूर्तिस्त्रिमूर्तिम् तमीडे अजम् कारणं कारणानां कारणानाम् केवलं भासकं भासकानां भासकानाम् तमः पारमद्यन्तहीनं प्रपद्ये परम् पावनं द्वैत्यहीनम् नमस्ते नमस्ते विभो विश्वमूर्ते नमस्ते नमस्ते चिदानन्दमूर्ते नमस्ते नमस्ते तपोयोगगम्य नमस्ते नमस्ते श्रुतिज्ञानगम्य प्रभो शूलपाणे विभो विश्वनाथ महादेव शम्भो महेश त्रिनेत्र शिवाकान्तशान्तः स्मरारे पुरारे त्वदन्यो वरेण्यो न मान्यो न गण्यः शम्भो महेश शूलपाणे गौरीपते पशुपते पशुपाशनाशिन् काशीपते करुणया जगदेतदेकस्त्वम् हंसिपासि विदधासि महेश्वरोऽसि त्वत्तो जगद्भवति देव त्वयेव तिष्ठति जगन् ऋढविश्वनाथ त्वयेव गच्छति लयम् जगदे तदीशा लिङ्गात्मके हरचराचरवेश्वपिन् इति श्रीमश्चकराचार्यविरचितवेदसारशिवस्तोत्रम् सम्पूर्णम्